येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीम् अद्य अस्माकं 30तमः वर्गः इतोपि पञ्चवर्गाः भवेयुः। पञ्चवर्गैः अस्माकम् इदं प्रकरणम् अत्र समाप्यते। तर्हि अद्य वयम् आरम्भं कुर्मः। ह्यः वयं दिक्पूर्वपदात् ङीप् इति पर्यन्तं वयं दृष्टवन्तः। दिक्पूर्वपदात् ङीप् इति तावत्पर्यन्तम् अस्माकं विषयः आसीत्। तत्र ङीषः स्थाने ङीपादेशः विहितः। तस्य उदाहरणमपि अस्माभिः दृष्टं प्राङ्मुखी इति। ङीषः स्थाने ङीपादेशेन मृणालिनी भवति म्यूट् स्थापयतु। तर्हि तत्र एवमस्ति। उदात्त तदेव अहं वक्तुकामः आसम्। अर्थात् ङीषः स्थाने ङीपादेशेन रूपे भेदः न भवति। तत्र तु केवलं स्वरभेदः भवति इति मया उक्तं ह्यः। तावत्पर्यन्तं वयं ह्यः चर्चितवन्तः। इदानीम् अद्य अग्रिमं सूत्रमस्ति वाहः इति सूत्रमस्ति। वाहः वाहः इति वाहन्तात् इति तस्य आशयः। वाह इति पञ्चम्यन्तं पदम्। वाह इति पञ्चम्यन्तं पदमस्ति। वाहः इति सूत्रम्। पश्यामः वयं तत्र विवरणं करिष्यामि। वाह इति पञ्चम्यन्तं प्रातिपदिकात् इति तु अस्ति। प्रातिपदिकात् इति वाह इति पञ्चमी अर्थात् वाहः प्रातिपदिकात् इत्यनुवृत्तस्य विशेषणम् इति अस्ति। तत्र तदन्तविधिः भवति। अन्यतो ङीष् इति सूत्रात् ङीष् इति अनुवर्तते। स्त्रियाम् अनुपसर्जनात् इति तु अधिकारः यथा पूर्वं चलति। अन्ये अधिकाराः तु भवन्त्येव। तत्र प्रत्ययः परश्चात् भवति। तर्हि तत्र एवमस्ति। अन्यतो ङीष् इति तत्र अनुवर्तते। तर्हि अत्रापि किं भवति? वाहन्तात् प्रातिपदिकात् ङीष स्यात् इति। ङीषेव भवति, तत्र स्वर्यते। वस्तुतः पूर्वसूत्रे किं भवति? ङीषेव तत्र भवति, परन्तु तत्र कश्चन ङीषेव अनुवर्तते, न ङीप् इति सिद्धान्तकौमुद्यां तत्र अस्ति। अत्रापि अस्ति ङीषेव स्वर्यते, न ङीप् इति अत्र अस्ति। अत्रापि ङीषेव अनुवर्तते, न ङीप् इति अत्रापि अस्ति। तस्य आशयः एवमस्ति। तत्र अन्यतो ङीष् इति अत्र प्रत्ययविधि प्रत्ययस्य अन्यतो ङीष् इत्येव भवितुमर्हति। तत्र ङीप् प्रत्ययः न भवति इति तस्य आशयः। कारणम् इतः पूर्वं तत्र ङीप् प्रत्ययः अस्ति खलु। पूर्वसूत्रे तु ङीप् इति अस्ति, तत्र ङीष् नास्ति, ङीप् इति अस्ति। तर्हि ङीप् अनुवर्तते वा ङीष् अनुवर्तते वा इति विषयः।
तर्हि तस्य उत्तरम् आचार्यः उक्तवान् तत्र किम् उक्तं तत्र ङीषेव अनुवर्तते न ङीप् तत्रैव स्वरविधानं कृतमस्ति स्वरितप्रयोगः कृतः तदेव स्वर्यते इति तत्र ङीषेव अनुवर्तते न ङीप् इति उक्तमस्ति तदेव स्वर्यते तत्र स्वर्यते इति तत्र ङीप् तत्र तस्य लाभः कः इति तत्र अग्रे प्रतिपादयति तत्र किमस्ति तत्र अग्रे तस्मिन् विषये प्रतिपादनमस्ति स्वर्यते इति उक्तं निप्रत्ययान्त वाहन्त प्रातिपदिकात् अर्थात् तत्र वह धातु अस्ति वह धातु निप्रत्ययान्तः वह धातु तर्हि वाह इति भवति तत्र वाह इति भवति वाह इति भवति चेत् तत्र वाहन्तात् प्रातिपदिकात् इति अस्ति अयं विषयः वेदविषयः अस्ति वेदविषयः अस्ति तेन तद् वैदिकविषयः एवमस्ति कुत्रचित् लोकेपि तस्य प्रवृत्ति अस्ति कुत्रचित् लोकेपि निचन्दवाह शब्दस्य वाह इति धातोः प्रयोगः लोके अपि कुत्रचित् अस्ति तेन कारणेन अत्र एतस्य यदुक्तमस्ति प्रतिपादनम् अस्ति ङीषेव स्वर्यते न ङीप् इति नियमानुसारं तत्र किं भवति तत्र ङीपेव भवति तस्यैव अनुवृत्तिः भवति पूर्ववर्ती सूत्रे ङीषव भवति ङीषः एव अनुवृत्तिः भवति पूर्वसूत्रे ङीप् अस्ति चेदपि तस्य अनुवृत्तिः न भवति तत्र ङीषेव भवति इति अनुवृत्तिसूचक स्वरितविधिः भवति यत्र अनुवृत्तिः भवति तत्र स्वरितेन तस्य सूचना भवति स्वरितविधिः भवति तत्र तत्र स्वरितविधिः तु ङीप् इत्यस्य अस्ति तेन कारणेन ङीपेव ङीष् इत्यस्य अस्ति ङीषेव तत्र अनुवर्तते ङीप् नास्ति इति ङीषेव स्वर्यते इति तत्र उक्तमस्ति एवं तावत्पर्यन्तं कुत्रचित् मम डिस्टर्बेन्स् भवति ध्वनिः आयाति अस्तु वहेः अयं निप्रत्ययान्तस्य निर्देशः अत्र वाहः इति अस्ति सूत्रे वाहः इति धातु कथमस्ति इति विवरणं करोति वह धातु अस्ति वह धातोः वह धातु एकवारं दर्शयामि वह धातोः णि इति प्रत्ययः एकक्षणम् वह धातु गणपाठः उद्घाटितः अस्माकं धातुपाठः अपेक्षितः वह इति धातु राइट वह धातु वह प्रापणे इति वयं जानीमः वहति इत्यपि रूपं भवति वहते इत्यपि रूपं भवति रूपद्वयं तत्र भवति वहति इति उभयपदी अस्ति वहति वहते इति रूपद्वयं भवति एतद् वह धातुः अस्ति वह धातोः तत्र किं भवति णि प्रत्ययस्य विधानं भवति सूत्रमस्ति वहेश्च इति सूत्रमस्ति वहेश्च इति सूत्रेण तत्र णि प्रत्ययः विधीयते णि प्रत्ययः भवति किं सूत्रमस्ति वहेश्च इति सूत्रमस्ति तत्र वहेश्च 3 to 34 न जानामि सूत्रं न अस्तु नाम वहेश्च इति सूत्रमस्ति तेन तत्र किं भवति कर्मणि उपपते तत्र णि प्रत्ययस्य विधानं करोति सूत्रं न दृश्यते अहं न जानामि किं जातं वहश्च इति वर्तते वहश्च इति अस्ति वा वहश्च क्षणं स वहेश्च नास्ति क्षम्यतां
वहः च right वहश्च मम मनसि कदाचित् वहेश्च इति एव मम स्मरणे आसीत् वहश्च इति अस्ति right वहः च इति तत्र किं भवति अयं नियमः वहेः धातोः छन्दसि विषये सुबन्धे उपपदे निप्रत्ययः भवति इति अस्ति पश्यतु वह धातु छन्दसि विषये सुबन्धे उपपदे निप्रत्ययः भवति इति निप्रत्ययः विधीयते तत्र अस्ति दित्यवाट् इति उदाहरणमस्ति दित्यवाट् तदेव वयम् अत्रापि कुर्मः अस्य प्रक्रिया किञ्चित् दीर्घा अस्ति दित्यवाट् च मे दित्यौहि च मे इति शुक्लयजुर्वेदस्य मन्त्रभागः अत्र दत्तः अस्ति उदाहरणाय दित्यवाट् च मे दित्यौहि च मे इति अस्ति तत्र एतदस्ति उदाहरणं तत्र दित्यवाट् इति शब्दः अत्र दत्तः अस्ति पश्यतु तर्हि वहश्च इति धातोः निप्रत्ययान्तः निप्रत्ययान्त एतदस्ति वाहे वाह इति वाह इति तत्र वह धातु तत्र अनन्तरं तस्य एकं वैशिष्ट्यमस्ति तद् वाह इति केवलधातु न भवति तदन्तविधिः अस्ति तत्र तदन्तविधिः अस्ति कारणं तत्र किमस्ति वाह इति भवितव्यं चेत् सुबन्ध उपपदं तु आवश्यकमेव सुबन्धे उपपदे इति नियमः अस्ति तत्र पश्यतु वह धातोः छन्दसि विषये सुबन्ध उपपदे निप्रत्ययः भवति तस्मात् तस्य आशयः कः निप्रत्ययः कदा भवति तत्र तदन्तविधिः भवति खलु तत्र सुब उपपदं भवति तर्हि तस्मादेव तत्र सर्वदा अयं विधिः तदन्तविधिः अस्ति अर्थात् वाह इति यस्य अन्ते भवति तदेव दित्यवाह इत्यादि प्रयोगः भवति दित्यवाह इत्यादि प्रयोगः भवति तदन्तविधिः भवति केवल धातोः निप्रत्ययः न भवति केवल धातोः तस्य प्रयोगः न भवति तदन्तविधिः अस्ति तस्मात् नीष् प्रत्ययः भवति इति अस्ति उदाहरणं तर्हि सूत्रार्थः स्पष्टः वह धातु इदानीं पश्यामः वह धातु वाह निप्रत्ययान्त वह वहेरयं निप्रत्ययान्तस्य निर्देशः सामर्थ्यात् तदन्तविधेः विज्ञानं तत्र वाहन्ताद् प्रातिपदिकात् स्त्रियां नीष् प्रत्ययः भवति इति सूत्रार्थः अत्र कौमुद्याम् अस्ति वाहन्ताद् प्रातिपदिकात् नीष् स्यात् इति अस्ति नीष् स्यात् इति तत्र सूत्रार्थः भवति नीशेव अनुवर्तते इत्यपि उक्तम् तत्र उदाहरणं दित्यवाट् च मे दित्यौहि च मे इति उदाहरणम् उदाहरणस्य प्रक्रियां पश्यामः वयं दित्यं वहति इत्यर्थे दित्यवाट् इति शब्दः भवति तत्र दित्यवाट् इति शब्दः तस्य एवमस्ति दित्यं वहति इत्यर्थे तत्र वह धातोः निप्रत्ययः तत्र एवमस्ति छन्दसि सहः वहश्च इति सूत्रद्वयं तस्मिन् प्रकरणे अस्ति छन्दसि वहः वहश्च इति सूत्रद्वयमस्ति कर्मणि उपपदे तत्र धातोः निप्रत्ययः तर्हि किं भवति दित्यं वहति प्रक्रियां पश्यामः निप्रत्ययः सर्वलोपी भवति इदानीं दित्यं वहति इत्यर्थे दित्य अम् त्यजतु इदानीं वयम् एवं कुर्मः वह इति भवति तस्मात् निप्रत्ययः भवति चेत् तत्र निप्रत्ययः भवति निप्रत्ययः सर्वलोपी अस्ति तत्र इकारस्य लोपः भवति नकारस्य लोपः भवति चुटु तदनन्तरं पुनः वकारस्य वेरपृक्तस्य इति नियमेन वकारस्यापि लोपः भवति चेत् तत्र किमपि नास्ति तत्र सर्वलोपी समासः सर्वलोपी प्रत्ययः नि इत्येव भवति
केवलम् अत्र वैशिष्ट्यं नाम किं भवति नित् अस्ति इति कृत्वा तत्र नित् अस्ति इति कृत्वा आदिवृद्धिः भवति आदिवृद्धिः भवति चेत् किं भवति अत्र एवं भवति दित्यवाह इति शब्दः इति प्रातिपदिकं भवति तर्हि मिलित्वा किं भवति दित्यवाह इति प्रातिपदिकं भवति तत्र एवमस्ति इति तत्र दित्यवाह इति स्थिते अनेन सूत्रेण ङीष् प्रत्ययः भवति अनेन सूत्रेण ङीष् प्रत्ययः भवति ङीष् प्रत्ययः भवति चेत् तत्र ङीष् प्रत्यय उत्तरं तत्र किं भवति ङीष् प्रत्ययः वयं जानीमः यदा वाह ऊट् इति नियमः अस्ति वाह ऊट् इति तत्र किं भवति वकारस्य संप्रसारणं तत्र किं भवति वकारस्य संप्रसारणं भूत्वा ऊट् भवति ऊट् इति तत्र आदेशः भवति संप्रसारणमेव तत्र किं भवति कथं भवति इति पश्यामः दित्य इति भवति तदनन्तरं वकारस्य स्थाने किं भवति अहं किञ्चित् ऊ इति भवति अनन्तरं किम् अस्ति आ अस्ति किञ्चित् भिन्नं करिष्यामि दित्य ऊ आ प इति अस्ति एव इ इति भवति इदानीं किं भवति अग्रे सन्धि विषये किं भवति संप्रसारणाच्च इति सूत्रं भवति संप्रसारणाच्च इति सूत्रेण किं भवति संप्रसारणाच्च इति सूत्रेण पूर्वरूप एकादेशः भवति पूर्वरूप एकादेशे दित्य ऊ एकादेशः भवति खलु ऊ ह इ इति भवति राइट दित्य ऊ ह इ इति भवति वयं जानीमः तत्र वृद्धिविधायकं सूत्रमस्ति एत्येतत्यूट्सु इति सूत्रमस्ति सन्धिप्रकरणे एत्येतत्यूट्सु इति सूत्रेण तत्र वृद्धि भवति अकार उकार वस्तुतः गुणः भवितुम् अर्हति परन्तु तस्य स्थाने अपवादरूपेण एत्येतत्यूट्सु इति सूत्रेण अत्र किं भवति वृद्धि भवति तर्हि दित्यौ इति भवति ह भवति इ इति भवति इ ङीष् तदनन्तरं किं भवति दित्यौहि इति प्रातिपदिकं भवति तस्मात् सुप्रत्ययस्य लोपे दित्यौहि इति रूपं भवति इति प्रथम एकवचनं दित्यौहि इति शब्दस्य प्रक्रिया एवं भवति किञ्चित् दीर्घा प्रक्रिया अस्ति परन्तु एतद् किञ्चित् उत्साहवर्धकमस्ति दित्यौहि इति भवति दित्यशब्दस्य एवमस्ति तत्र दित्यशब्दस्य वयोवस्था अस्ति यदा दित्य इत्युक्ते यदा यदा गौः भवति गौः तस्य षण्मास वयः दित्य इत्युच्यते षण्मासिकः वयः तत्र षण्मासिकं वयः दित्यः इत्युच्यते तर्हि दित्य इति शब्दः अस्ति तृतीयवयः इति दित्य इति तस्य आशयः तत्र किमस्ति न तथा नास्ति तथा नास्ति प्रथमषण्मासस्य एकवयः इति अस्ति गौः एवमेवं तत्र पुरातनकालस्य एका सूचना अस्ति षण्मासिक गौ तस्य एकवयः इति अस्ति यदा अस्माकम् एकवर्षस्य एकवयः इत्युच्यते तथा न दृश्यते अत्र षण्मासस्य एकवयः इति तादृश त्रिवयः एकदित्यः भवति अर्थात् वय इत्युक्ते षण्मासः त्रिवय किं भवति एकदित्य भवति इत्युक्ते 6 + 6 + 6 इत्युक्ते तत्र किं भवति सार्धैकवर्षस्य गौः इत्यर्थे एकदित्यः इति तत्र प्रयोगः भवति
यदा तस्य नाम अस्ति यदा सार्धैकवर्षस्य गोवत्स इति शिशु तत्र बचिया इति वदति तस्य दित्यौही इति नाम उच्यते। दित्यौही इत्युक्ते सार्धैकवर्षात्मका गौ दित्यौही सार्धैकवर्षात्मका गौ दित्यौही इति प्रयोगः भवति। दित्यौही इति प्रयोगः भवति। इति अस्ति तत्र दित्यौही इति रूपं भवति। लोकेऽपि प्रयुज्यते इति वदति तत्र तत्र लोकेऽपि लोकेऽपि एतस्य प्रयोगः अस्ति। तत्र किप्पु प्रत्ययान्तः शब्दः भवति। अस्तु नाम लोकेऽपि प्रयुज्यते इति दृश्यते अत्र विवरणेषु दृश्यते। वैदिकप्रयोगेऽपि अस्ति अत्र लौकिकप्रयोगेऽपि अस्ति इति दृश्यते। दित्यौही इति शब्दः तर्हि दित्यौही इति शब्दस्य अर्थः स्पष्टः जातः अर्थात् सार्धैकवर्षस्य गौ इत्यर्थः। रैट् अग्रे गच्छामः। वाहः इति वाहन्तात् प्रातिपदिकात् ङीषेव इति भवति। दित्यौही च मे इति अभवत्। अग्रिमं सूत्रमस्ति सख्यशिष्वीति भाषायाम् इति अस्ति। पश्यतु सख्यशिष्वीति भाषायां सखी अशिष्वी इति भाषायाम् इति तत्र पदच्छेदः। किमस्ति सखी पश्यतु सखी अशिष्वी इति अस्ति। सखी अशिष्वी इति भाषायाम् इति चतुष्पदं सूत्रं। सखी अशिष्वी इति भाषायाम् इति ङीष् इति अनुवर्तते। अनुपसर्जनात् इति अत्र अनुवर्तते। तत्र एवमस्ति सखी शब्दः अशिष्वी शब्दः एतयोः द्वयोः निपातनं करोति स्त्रीलिङ्गे स्त्रीत्वविवक्षायाम् एवमस्ति सखी तथा अशिष्वी एतयोः द्वयोः अपि भाषायां निपातः क्रियते इति अस्ति। अतः सखी अस्ति तदेव इति शब्दः प्रकारे भाषायाम् इत्यस्य अनन्तरं द्रष्टव्यम् इति। अर्थात् सखी अशिष्वी भाषायाम् इति अन्वयः करणीयः इति तस्य आशयः। सखी अशिष्वी भाषायाम् इति किं करणीयम् इति द्रष्टव्यम् इत्यर्थः। इति द्रष्टव्यम् इति वयम् अध्याहारं कुर्मः। द्रष्टव्यम् इति तत्र नास्ति परन्तु वयम् अध्याहारं कुर्मः। कारणं सूत्रमस्ति खलु तत्र क्रियापदं तु न भवति परन्तु वयं तदर्थं वयम् अध्याहारं कुर्मः चेत् किञ्चित् अर्थस्य सरलता भवति। वृत्ति किं करणीयं सखी अशिष्वी भाषायाम् इति द्रष्टव्यम् इति तस्य विवरणं कुर्मः। यदि एवं विवरणं कुर्मः चेत् किञ्चित् अवगमने सारल्यं भवति। तर्हि कौमुदीकारः वदति कौमुदीकारस्य एवमस्ति इति शब्दः कस्मिन् अर्थे प्रकारे भाषायां प्रकारे प्रकारः नाम किमस्ति प्रकारः नाम तस्य विवरणमपि कुत्रचित् स्यात् तत्र लौकिकप्रयोगे इति भाषा तत्र प्रकारे प्रकारः इत्युक्ते सजातीयता इत्यर्थः। प्रकारः नाम सजातीयता इत्यर्थः। सादृश्यं प्रकारार्थे सादृश्यार्थे अर्थात् लोकेऽपि प्रयोगः भवति तत्सदृशं वेदेऽपि प्रयोगः भवति। तत्सदृशं वेदेऽपि प्रयोगः कुत्रचित् भवति। यथा
यथा लोके प्रयोगः अस्ति तथा तथा कुत्रापि अस्ति वेदेपि कुत्रचित् प्रयोगः अस्ति इत्येतस्य आशयः तस्य आशयः अन्यथा आचार्यः सख्याशिष्वीति इति शब्दस्य प्रयोगस्य आवश्यकता नास्ति सख्याशिष्वी भाषायाम् इति पर्याप्तम् सख्याशिष्वी भाषायाम् इति वदति चेत् एवं भाषायां शब्दद्वयं निपात्यते इत्यर्थः तत्र भवति चेत् पुनः इति शब्दस्य आवश्यकता नास्ति तत्र इति शब्दस्य पश्यतु व्याकरणे एवम् अस्ति बहु सूक्ष्मं चिन्तनं भवति इति इत्यस्य को लाभः यदि निपातः क्रियते तर्हि केवलं भाषायां निपातः क्रियते तर्हि सख्यशिष्वी भाषायाम् एतावत् पर्याप्तम् इति किमर्थम् इति इत्यस्य कुत्रापि निपातने एवम् इति नास्ति तर्हि इति इत्यस्य आचार्यस्य प्रयोगस्य कश्चन लाभः स्यातेव कः लाभः तर्हि एतदेव अस्ति तेन छन्दस्यपि क्वचित् इति अर्थः तस्य आशयः तेन छन्दस्यपि क्वचित् इति कुत्रचित् वेदेषु अपि एतस्य प्रयोगः अस्ति वेद आधेनवो धुनयन्तामशिष्वीः इति प्रयोगः अस्ति आधेनवो धुनयन्तामशिष्वीः इति तत्र दृश्यते यदा सिद्धान्तकौमुद्यां तदस्ति तत्र उदाहरणं दत्तमस्ति अशिष्वी इत्यस्य शिशुना विना इत्यर्थः अशिष्वी इति शिशुना विना इति तस्य आशयः लोके सखी इति शब्दः अस्ति सखी शब्दः अस्ति सखी शब्दस्य स्त्रीत्वविवक्षायां सखी इति ङीष् प्रत्ययान्तः भवति इति तस्य आशयः वयं जानीमः तत् रूपं तु वयं जानीमः सखी सख्यौ सख्यः तत्र किम् अस्ति सखी इति शब्दः तत्र मूलशब्दः सखी शब्दात् अनेन निपातेति ङीष् निपात्यते चेत् तत्र किं भवति यस्य इति अकारलोपे तत्र सखी इति भवति तस्मात् सुप्रत्ययस्य लोपे तत्र किं सखी इति प्रथमा एकवचनं भवति सखी इति प्रथमा एकवचनं भवति राइट निपातितं रूपमस्ति अशिष्वीः इति अस्ति अशिष्वी इति आधेनवो धनुयन्तामशिष्वीः इति वेदोऽपि उदाह्रियते अत्र तत्र एवमस्ति किं भवति अशिशु इति शब्दः अशिशु शिशुना विना इति अस्ति अशिशुना न विद्यते शिशुः यस्याः इति तस्य समासः किमस्ति अलौकिकविग्रहः न विद्यते शिशुः यस्याः स अशिशु इति भवति तत्र किं भवति समासे किं रूपं भवति आशिशु इति प्रातिपदिकं भवति अशिशु न विद्यते शिशुः यस्याः सा इत्यर्थे अशिशु इत्यस्मात् ङीष निपात्यते अशिशु उकारस्य स्थाने यणादेशः भवति वकारः भवति तर्हि किं भवति अशिष्वी इति प्रातिपदिकं भवति अशिष्वी इति प्रातिपदिकं भवति तस्मात् सुप्रत्ययस्य हल्ङ्गादिलोपे किं भवति अशिष्वी इति प्रथमा एकवचनं रूपं भवति अशिष्वी इति प्रथमा एकवचनं रूपं तत् एवमस्ति तस्य प्रक्रिया एवमस्ति अशिष्वी इति तर्हि तत्र एवं रूपद्वयं तत्र अस्ति अशिष्वी शिशुना विना इति अमरकोशे यदि तस्य द्वितीया बहुवचनस्य विवक्षा भवति चेत् अशिष्वीः इति भवति तत्र उदाहरणे अशिष्वीः इति अस्ति तत्र शस् प्रत्ययस्य तत्र अस्ति
अनन्तरं ङीष् प्रत्ययः सर्वत्र भवेत् इत्यपि नास्ति। ङीष् प्रत्ययः कुत्रचित् ङीष् न भवति इत्यपि अस्ति। यदा उदाहरणाय वेदेषु कुत्रचित् प्रयोगः अस्ति, सखा सप्तपदी भव इति प्रयोगः अस्ति। सखा सप्तपदी भव इति प्रयोगः अस्ति। तर्हि तत्र सखा सप्तपदी भव इत्यत्र किमस्ति? तत्र ङीष् प्रत्ययः नास्ति। सखा इत्येव स्त्रीलिङ्गेपि सखा इत्येव दृश्यते। स्त्रीत्वविवक्षायामपि सखा इत्येव तत्र दृश्यते। तेन किमस्ति? तत्र एवं नास्ति, अर्थात् नियमेन नित्यरूपेण तत्र भवति इति नास्ति, कुत्रचित् तथा वेदेपि नास्ति। शेखरे लघुशब्देन्दुशेखरे काचित् चर्चा अस्ति अस्मिन् विषये। लघुशब्देन्दुशेखरकारस्य मते तत्र इति शब्दस्य चक च इत्यर्थः इति अस्ति। इति तत्र दत्तमस्ति खलु। आं किम् उक्तवान्? इति इत्यस्य प्रकारः इत्यर्थः, सजातीयता इत्यर्थः, सदृशत्वं तत्र दर्शयति इति इत्यस्य। शेखरे तु च इति अर्थः दत्तः अस्ति इति इत्यस्य। तेन किं भवति? इति इत्यस्य चकारार्थः स्वीक्रियते चेत् भाषायां वेदे च इत्यर्थः भवति। भाषायां च इत्यनेन इति इत्यस्य च इत्यर्थः। तर्हि भाषायाम् इत्युक्ते भाषायां वेदे च इत्यर्थः भवति। यदि सः प्रयोगः पाणिनेः सम्मतः अस्ति चेत् तत्रैव अहम् उक्तवान्, सख्यशिश्वी इत्येव सूत्रं करोति स्म। तेन नागेशभट्टस्य अपेक्षया अत्र दीक्षितस्य मतं किञ्चित् इतोपि योग्यं दृश्यते। दीक्षितस्य मतं योग्यमस्ति। किमर्थं? यदि च इत्यर्थः स्वीकरणीयः आसीत् तर्हि सख्यशिश्वी इति पर्याप्तमासीत्। इति शब्दस्य विनापि सः अर्थः भवति। तत्र लोके वेदे च भवति, तत्र किमपि नास्ति इति तत्र अस्ति एषः आशयः। तर्हि एवं तावदेव तत्र तस्मिन् विषये वक्तव्यमस्ति एतस्य सूत्रस्य विषये। तत्र अग्रे गच्छामः। अग्रिमं सूत्रं जातेरस्त्रीविषयात् अयोपथात् इति अग्रिमं सूत्रमस्ति। जातेरस्त्रीविषयात् अयोपथात् इति सूत्रं, सूत्रस्य विवरणं पश्यामः। जातेः अस्त्रीविषयात् अयोपथात् इति तत्र त्रिपदं सूत्रं। जातेः अस्त्रीविषयात् अयोपथात् इति त्रिपदं सूत्रम्। तत्र एवमस्ति, जातेः, जातेः इति जात्या, जात्ये, जाति इति तु किं भवति? जातेः तु प्रत्ययः न भवति। जातेः इति प्रत्ययः न भवति न। जाति, जाति तु किमस्ति? अमूर्धमस्ति, तस्मात् कुत्र प्रत्ययः भवति? तर्हि जातेः इत्युक्ते जातिवाचकात् इत्यर्थः। जातेः इत्यस्य जातिवाची यत् प्रातिपदिकं तस्मात् इत्यर्थः। जातेः इत्युक्ते जात्या इत्युक्ते स्ववाचकशब्दः लक्ष्यते। अर्थे तु कार्यसम्भवः न भवति। अर्थे तु कार्यसम्भवः अभावात् तत्र स्वरूपं तु न गृह्यते। तत्र जात्या इत्युक्ते जातिवाचकात् इत्यर्थः। जातिवाचकात् प्रातिपदिकात्। पुनः द्वितीयः शब्दः अस्ति तत्र अस्त्रीविषयात् इति। अस्त्रीविषयात् इति, अस्त्रीविषयात् इत्युक्ते तत्र एवमस्ति, तत्र अनन्यभावः, अन्ये न भवति इति। अर्थात् स्त्रीविषयः नियमेन वाच्या, स्त्रीविषयः नियमेन वाच्या यस्य सः इति स्त्रीविषयः। स्त्रीविषय शब्दस्य व्युत्पत्तिं वदामि। किमस्ति? स्त्रीविषयः इति। स्त्रीविषयः नियमेन वाच्या यस्य सः इति। स्त्रीविषयः यस्य सः, विषयशब्दस्य अर्थः अस्ति नियमेन वाच्या इति। इत्युक्ते तस्य आशयः किमस्ति? स्त्रीविषयः इत्युक्ते
नित्यस्त्रीलिङ्गः इत्यर्थः। स्त्रीविषयः इत्युक्ते नित्यस्त्रीलिङ्गः। तादृशो न भवति इति अस्त्रीविषयः। तादृशो न भवति इति अस्त्रीविषयः। अर्थात् यः यत् प्रातिपदिकं नित्यस्त्रीलिङ्गं न स्यात् तादृशं प्रातिपदिकम् इति किं वदति? अस्त्रीविषयात्। अस्त्रीविषयात् इति तस्य अर्थः। तर्हि जातेः इत्युक्ते जातिवाचकात्, अस्त्रीविषयात् अर्थात् न नित्यस्त्रीलिङ्गात् इत्यर्थः। नित्यस्त्रीलिङ्गात् नित्यस्त्रीलिङ्गं न भवति इत्यर्थे तत्र नित्य इत्यस्य अर्थे तत्र विषयशब्दः प्रतिपादितः। नित्य इति अर्थे नित्यार्थस्य प्रतीतिनिमित्तं तत्र सूत्रे विषयशब्दस्य प्रयोगः कृतः। सूत्रे विषयशब्दस्य प्रयोगः किं दर्शयति? सूत्रे विषयशब्दस्य प्रयोगः एतदस्ति, तत्र नित्य इत्यस्य अर्थे तत् प्रयुक्तः अस्ति। नित्य शब्दस्य अर्थः तत्र विवक्षितः अस्ति, राइट? तर्हि अस्त्रीविषयः इत्युक्ते यः यत् प्रातिपदिकं नित्यस्त्रीलिङ्गं न भवति तत् इत्युक्ते त्रिषु लिङ्गेषु यस्य प्रयोगः भवति तत् इत्यर्थः। त्रिषु लिङ्गेषु वा लिङ्गद्वये वा भवतु। किमर्थम् इत्युक्ते केवलं तत्र एतत् नास्ति, किं नास्ति, नित्य केवल स्त्री भिन्ना इत्यर्थः नास्ति तत्र। अस्त्रीविषयः इत्युक्ते केवलं स्त्री भिन्ना इत्यर्थः नास्ति। एवम् आवश्यकं चेत् अस्त्रीविषये इति एतावत् दीर्घवक्तव्यस्य अस्त्रियाः इति पर्याप्तमासीत् सूत्रे। तत्र अस्त्रियाः इति पर्याप्तमासीत्, माने स्त्री भिन्ने इत्यर्थः स्वीकरणीयः चेत् तर्हि अत्र पश्यतु, अस्त्रीविषयादित्यस्य आशयः एवमस्ति, अस्त्रियाः इति कर्तुं शक्यमासीत्। तर्हि आचार्यस्य मतं स्पष्टमस्ति, अत्र नित्य अर्थाय नित्यम् इत्यर्थे तत्र विषयशब्दस्य प्रयोगः कृतः इति। तर्हि इदानीं शब्दानां परिचयः द्वितीयशब्दस्यापि अभवत्। जातेः इत्युक्ते जातिवाचकात्, अस्त्रीविषयात् इत्युक्ते किं भवति? नित्यस्त्रीलिङ्गभिन्नात् इत्यर्थः। नित्यस्त्रीलिङ्गभिन्नात् इत्यर्थः अस्त्रीविषयात् इति। एतदभवत्। तदनन्तरं पुनः तृतीयः शब्दः अस्ति अयोपथात् इति। तृतीयः शब्दः अयोपथात् इति अस्ति। अयोपथात् इत्युक्ते तत्र किं भवति? उपधायां यस्य यकारः नास्ति तादृशः अयोपथात् इति तृतीयः शब्दः। अयोपथात् इति। इदानीं सर्वे शब्दाः अत्र इदानीं चर्चिताः। तत्र किं किम् अस्ति? न यकारः उपधायां यस्य सः इति अयोपथः। न विद्यते यकारः उपधायां, न विद्यते यकारः उपधायाम् इति अयोपथः। अयोपथः। तर्हि एते सर्वे शब्दाः इदानीं चर्चिताः। उपधायां यकारः न भवति तादृशः इत्यर्थः। तर्हि एवं तर्हि जातिवाची इदानीं वयं समन्वयं कुर्मः सूत्रार्थस्य। जातिवाची यत् प्रातिपदिकं न च स्त्रियाम् एव नियतम् अस्त्रीविषयम् अयकारोपथं च तस्मात् स्त्रियां ङीष् प्रत्ययः भवति इति सूत्रार्थः काशिकायां। किमस्ति? जातिवाची यत् प्रातिपदिकं, पुनः किम् उक्तं? न च स्त्रियामेव नियतम्, न च स्त्रियामेव नियतम् इत्युक्ते अनित्य स्त्री इति अर्थात् नित्यस्त्रीलिङ्ग भिन्नम् इति। नियतम् अस्त्रीविषयम् अकारोपथम् अयकारोपथम् अर्थात् यकारः उपधायां नास्ति, न विद्यते तादृश प्रातिपदिकात्। तस्मात्
स्त्रियां स्त्रीत्वविवक्षायां नीष् प्रत्ययः भवति इति सूत्रार्थः। नीष् प्रत्ययः भवति इति सूत्रार्थः। एवं किञ्चित् दीर्घं विवरणम् अस्ति एतस्य सूत्रस्य। तत्र पुनरेकवारं पश्यामः वयं। पुनरेकवारं पश्यामः तत्र किं किमस्ति पुनरेकवारं पश्यतु। जातिवाजी यत् प्रातिपदिकं न च स्त्रियामेव नियतम् अस्त्रीविषयम् अकारो अयकारोपधं च तस्मात् स्त्रियां नीष् प्रत्ययः भवति। सर्वेषां शब्दानां परिचयः जातः इति मन्ये। सिद्धान्तकौमुद्यां पश्यामः। जातिवाची यन्न च स्त्रियां नियतम् अयोपधं ततः स्त्रियां नीष स्यात् इति अस्ति। जातिवाची यन्न च स्त्रियां नियतम् अयोपधम् अर्थात स्त्रिया न नियतम् अर्थात नित्य स्त्रीलिंग भिन्नम् इत्यर्थः। पश्यतु, जातिवाची यत् न च स्त्रियां नियतम्, न च स्त्रियां नियतम्, न च स्त्रियां नियतम् इत्युक्ते नित्य स्त्रीलिंगं यद् न तत् नित्य स्त्रीलिंग भिन्नम् इत्यर्थः। नित्य स्त्रीलिंग भिन्नम् अयोपधं यकार अयकारोपधं ततः स्त्रियां नीष् स्यात् इति तत्र अस्ति। तदनन्तरं एतावत्पर्यन्तं तत्र विवरणं कृत्वा आचार्यः अग्रे इदानीम् अत्र कश्चन शब्दः प्रयुक्तः अस्ति। जातिः इति शब्दः प्रयुक्तः। जातिशब्दस्य प्रयोगः कृतः अस्ति अत्र। तर्हि जातिः नाम का इति विषये आचार्यः किञ्चित् विवरणं करोति। तत्र का नाम जातिः? अत्र व्याकरणशास्त्रे अस्माकं मते जाति नाम किं भवति इति विषये किञ्चित् तत्र वार्तिकत्रयमस्ति अथवा तत्र एवमस्ति। तत्र किं वदामः वयं प्रथमलक्षणं, द्वितीयलक्षणं, तृतीयलक्षणम् इति लक्षणत्रयं जातिविषयकम् अत्र आचार्यः प्रतिपादयति। तस्य उदाहरणानि अपि प्रतिपादयति। तेन सह वयम् अग्रे गच्छामः। प्रथमं तत्र अस्ति आकृतिग्रहणा जातिः इति प्रथमं वार्तिकम्। आकृतिग्रहणा जातिः इति अस्ति। जाति इत्यस्य कः अर्थः इति अस्ति। जननेन या प्राप्यते सा जातिः इति अस्ति लोके। जननेन या प्राप्यते, यदा वयं वदामः खलु एषः एतस्यां जातौ इति सर्वं प्रयोगः लोके भवति। तर्हि तत्र जननेन या प्राप्यते सा जाति इति एकमस्ति, इति एकं लक्षणं लोके अस्ति। नित्यत्वे सति एकत्वे सति अनेकवृत्तित्वं जातिः इत्यपि लक्षणमस्ति। किमस्ति? नित्यत्वे सति एकत्वे सति अनेकवृत्तित्वं जाति। यदा तत्र एवमस्ति तदपि जाति अस्ति, परन्तु तद् वयम् अत्र स्वीकर्तुं न शक्नुमः। यदा उदाहरणाय शुक्लः इति अस्ति, तद् नित्यमस्ति, शुक्लवर्णः नित्यमस्ति, एकमस्ति, परन्तु अनेकवृत्तिः अस्ति। अनेकवृत्तिः अस्ति। शुक्ला गौः अपि भवति, शुक्ला अन्यदपि भवति, तर्हि अनेकवृत्तिः भवति, अनेकवृत्तित्वं भवति। तर्हि लक्षणं युक्तं, तर्हि जातिलक्षणमस्ति शुक्ले। तर्हि शुक्लादि वस्तुतः शुक्लः गुणः अस्ति, न तु जातिः। शुक्लः गुणः अस्ति, न तु जातिः। रैट्? तर्हि अस्माकं यदा नैयायिकानां तादृशानाम् अन्य इतर दार्शनिकानां तत्र मतमस्ति नित्यत्वे सति एकत्वे सति अनेकवृत्तित्वं जातिः इति। तत् जातिलक्षणं वयं स्वीकर्तुं न शक्नुमः। यदि तत् जातिलक्षणं स्वीकुर्मः चेत् शुक्लः अपि अत्र जातिः भवति। वस्तुतः शुक्लः गुणः अस्ति, तेन तत्र अयं विषयः न भवति। तत्र शुक्ली इति प्रयोगः नास्ति खलु। तत्र जातिवाच यदि शुक्लशब्दस्य जातिवाचकत्वं प्राप्नोति चेत् शुक्ला इति भवति खलु। तत्र शुक्ला सरस्वती इति प्रयोगः भवति खलु। सर्वशुक्ला सरस्वती इति तत्र प्रसिद्धप्रयोगः अस्ति। तर्हि शुक्ला इत्येव प्रयोगः भवति, शुक्ली इति प्रयोगः नास्ति कुत्रापि। तर्हि तत्र किमर्थम् इत्युक्ते एतद् व्याकरणसिद्धान्तानुसारं
तत्र जातिवाचकत्वं नास्ति। तर्हि एतद् लक्षणे अपि तत्र योग्यता नास्ति व्याकरणविषये। तस्मादेव तत्र आचार्यः तत्र प्रथमं लक्षणम् उक्तवान् किमस्ति आकृतिग्रहणा जातिः इति। यदा शुक्लाशाटी इत्यादि प्रयोगः अस्ति, शुक्लिशाटी इति न वदति। एवमस्ति। अनन्तरं तत्र कठी औपगवी इत्यादि प्रयोगाः भवन्ति। तत्र तत्र किं भवति, तत्र अव्याप्ति भवति। कठ अनन्तरम् औपगव इत्यादिषु अस्ति खलु, तदेवमपि नास्ति। किं नास्ति, नित्यत्वे सति एकत्वे सति अनेकवृत्तित्वं नास्ति तस्य। कठस्य वा उपगोः अपत्यम् औपगवी इति तत् विवरणं करिष्यामि अग्रे। एतत् सर्वं वयम् एकैकं स्वीकृत्य कुर्मः। तत्र अव्याप्तिः भवति, तत्र अव्याप्तिः भवति, तत्र ङीष् न भवति, कारणं जातिरेव न भवति तत्र। एतस्य नियम एतं लक्षणं स्वीकुर्मः चेत् कठशब्दस्य जाति इति न भवति, औपगु इत्यस्य तत्र जातित्वं न भवति, इति अव्याप्तिः भवति। तर्हि शुक्ला इत्यादि गुणेषु अतिव्याप्तिदोषः भवति, कठी औपगवी इत्यादिषु अव्याप्तिदोषः भवति इति तादृश वृत्ति नित्यत्वे सति एकत्वे सति अनेकवृत्तित्वं जातिलक्षणं वयं स्वीकुर्मः चेत् अव्याप्तिदोषः अपि अस्ति, अतिव्याप्तिदोषः अपि अस्ति। तो अस्माभिः नवीनं किमपि तत्र करणीयं भवति लक्षणम् इति कृत्वा वार्तिकम् आकृतिग्रहणा जातिः इति प्रथमं लक्षणम् उक्तम्। अनुगतसंस्थानम् इति। आकृति इत्युक्ते यस्य कस्यापि कमपि विषयं ज्ञापयितुं तत्र यद् भवति स जातिः इति। तदेव तत्र उक्तमस्ति अनुगतसंस्थानव्यङ्ग्या इति तत्र अस्ति। आकृतिः इत्युक्ते अवयवसन्निवेशविशेषः इत्यर्थः। आकृतिः नाम किमस्ति, अवयवसन्निवेशविशेषः। गृह्यते इति ग्रहधातोः ल्युट् प्रत्ययान्तः शब्दः ग्रहणम् इति। ग्रहणशब्दः कस्मिन् अर्थे, गृह्यते इति ग्रहणम्, गृह्यते इति ग्रहणम्, ज्ञायते अनेन इति अर्थः। कः गृह्यते इत्युक्ते ज्ञायते अनेन इति। एवम् आकृति इत्यस्य अवयवसन्निवेशविशेषः आकृतिः ग्रहणम् इति। आकृतिः ज्ञानसाधनं भवति। अवयवसन्निवेशविशेषः कस्यचित् ज्ञानसाधनं भवति चेत् इति आकृतिग्रहणम् इति। अर्थात् विशेष अवयवः भवति, विशेष अवयवसन्निवेशः भवति। विशेष अवयवसन्निवेशेन कस्यचित् तदेव आकृतिः ग्रहणम्। आकृतिः ग्रहणम् इत्युक्ते आकृतिः ज्ञानसाधनम् अथवा व्यञ्जकं यस्याः सा आकृतिग्रहणा जातिः इति तस्य विग्रहवाक्यम्। किं भवति विग्रहवाक्यं? किमस्ति? आकृतिः ग्रहणम् इस् इक्वल् टु आकृतिः ग्रहणम् इत्युक्ते ज्ञानसाधनं। ग्रहणं नाम ज्ञानसाधनं। तर्हि आकृतिः ज्ञानसाधनम्, आकृतिः ज्ञानसाधनम् अथवा आकृतिः व्यञ्जकम्। आकृतिः व्यञ्जकं यस्याः सा जाति, आकृतिग्रहणा जाति। लिखित्वा स्थापयन्तु, अन्यथा भवन्तः विस्मरन्ति। आकृतिग्रहणा जातिः इति। आकृतिग्रहणा जातिः इति तत्र एवमस्ति। एतत् सर्वं मया यदुच्यते तत्सर्वं भवताम् अत्र मनोरमायां, प्रौढमनोरमायां तत्र दत्तमस्ति। भवन्तः ततः अपि द्रष्टुं शक्नुवन्ति। किमपि अत्र नवीनं किमपि अहं न उक्तवान्, तत्सर्वम् अत्र अस्ति, भवन्तः अनन्तरं द्रष्टुं शक्नुवन्ति। आकृतिः अवयवसन्निवेशविशेषः गृह्यते अनेन इति ग्रहणं। ग्रहणं नाम व्यञ्जकं। तत्र ग्रहधातोः करणे ल्युट्, सामान्ये नपुंसकम्। आकृतिः ग्रहणं यस्याः इति विग्रहः इति तत्र एवमस्ति।
तत्र वस्तुतः ल्युट् प्रत्ययः ल्युट् प्रत्ययस्य अनादेशः भवति इति तत्र ग्रहणम् इच्छाः इति विग्रहः उपसर्जनत्वम् अस्ति इति कृत्वा तत्र टिट्ठाणम् इति सूत्रेण ङीपु प्रत्ययः न भवति तत्र टापु प्रत्ययः भवति ग्रहणा इति तत्र आकृति ग्रहणा जाति इति उक्तम् आकृति ग्रहणा इति तत्र किं भवति उपसर्जनम् अस्ति इति कृत्वा तत्र किं भवति ङीपु प्रत्ययः तत्र न टापु प्रत्ययः तत्र एव अस्ति आकृतिग्रहणा इति आकृतिग्रहणा इत्यस्य इदानीम् अनुगत संस्थान व्यङ्ग्या इत्यर्थः अनुगत संस्थान व्यङ्ग्या इति अनुगत संस्थान व्यङ्ग्या इति अहं तस्यापि विवरणम् उक्तवान् अनुगत संस्थानं नाम अवयव समूहद्वारा यद् व्यक्तं भवति तत् इति यदा उदाहरणं पश्यतु अत्र जलसमीप प्रदेशः आकृति विशेष विशिष्टः तटः अतः तटत्वम् आकृति व्यङ्ग्यत्वात् जातिः पश्यतु यदा जलसमीप प्रदेशः समुद्रमस्ति नदी अस्ति तस्य समीप प्रदेशः आकृति अस्ति अवयवसन्निवेशः अस्ति तत्र नदी अस्ति नद्याः पार्श्वे नद्याः समीप प्रदेशः तटः इति तत्र किमस्ति जलसमीप प्रदेशः आकृति विशेष विशिष्टः तस्य विशेष आकृतिः अस्ति अवयवसन्निवेशः अस्ति तस्मात् तटः इति उच्यते अतः तटत्वं तस्य भावः अतः तटत्वम् आकृति व्यङ्ग्यत्वात् तटत्वं नाम आकृत्या व्यज्यते तत्र नदी भवति अथवा जलप्रदेशः भवति जलसमीप प्रदेशः तटः इति आकृति व्यङ्ग्यत्वम् अस्ति तस्य आकृति व्यङ्ग्यत्वात् जातिः इति अस्ति अनन्तरं तटशब्दस्य जातिवाचित्वम् अस्ति इदानीं वयं ज्ञातवन्तः अवयवसन्निवेशः अस्ति जलसमीप प्रदेशः आकृति विशेषः विशिष्टः तटः अतः तटत्वम् आकृति व्यङ्ग्यं तटत्वम् आकृति व्यङ्ग्यत्वात् किं भवति जाति अतः तटशब्दस्य जातिवाचित्वात् इतः पठन्तु अतः तटशब्दस्य जातिवाचित्वात् अनन्तरं तटशब्दस्य वैशिष्ट्यं वयं जानीमः प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति लिङ्गमात्राद्य अधिके इत्यत्र तटः तटी तटम् इति उदाहरणं तटः तटी तटम् इति उदाहरणं किमर्थम् अयं शब्दः किं भवति अनियतलिङ्गमस्ति तेन कारणेन नित्यस्त्रीलिङ्गं नास्ति सर्वदा तटी इति प्रयोगः नास्ति तटः इत्यपि प्रयोगः अस्ति तटम् इत्यपि प्रयोगः अस्ति तटी इति प्रयोगः अस्ति तस्मादेव एतादृशशब्दाः अनियतलिङ्गाः अलिङ्गाः भिन्नाः अनियतलिङ्गाः भिन्नाः नियतलिङ्गाः भिन्नाः एवं त्रिधा लिङ्गत्वं भवति नियतलिङ्गः नेदलिङ्गं प्रातिपदिकम् अनियतलिङ्गं प्रातिपदिकम् अलिङ्गं प्रातिपदिकमपि अस्ति यदि अव्ययशब्दाः सर्वे अलिङ्गं प्रातिपदिकम् अस्तु नाम तर्हि ङीष् भवति इति कृत्वा तत्र किं भवति ङीष् भवति तर्हि पुनरेक पश्यतु अनुगत संस्थान व्यङ्ग्य इत्यर्थः तटी इति अस्ति तटी इति शब्दः भवति चेत् तत्र किमपि नास्ति इदानीं प्रक्रिया तु किमपि नास्ति प्रक्रिया तु अत्यन्तं सरला अस्ति किमस्ति तट इति शब्दः तट इति प्रातिपदिकं तस्मात् अनेन सूत्रेण ङीष् प्रत्ययः इदानीं तटशब्दस्य किमर्थं ङीष् प्रत्ययः अनेन सूत्रेण भवति इति वयं ज्ञातवन्तः अनुगत तत्र जातिवाचकत्वम् अस्ति तस्मिन् आकृतिग्रहणा जाति इति नियमानुसारं लक्षणानुसारं जातिवाचकत्वम् अस्ति तत्र उपधायां यकारः नास्ति अनियत अस्त्रीविषयः अस्ति अनियत लिङ्गमस्ति स्त्रीलिङ्गमस्ति
तर्हि तटशब्दस्य एतत् लक्षणत्रयम् अस्ति। किं किं? जातिवाचकत्वम्, अस्त्रीविषयत्वम्, अयकारोपधत्वम्। यकारः उपधायां नास्ति इति। तर्हि एवमस्ति तट इति, अनन्तरं तट इ इति, यस्य इति च इति अकारलोपे केषाञ्चन महती निद्रा भवति इव दृश्यते। त ति इति भवति। अस्तु, हरि तटी इति अस्ति खलु? तटी इति तटी इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य लोपे किं भवति? तटी इति प्रथमा एकवचनं। एतत् वयं प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति एकवारं स्मरामः। तर्हि अनुगतसंस्थानव्यङ्ग्या इत्यर्थः तटी इति उदाहरणम् इति अयं विषयः अत्र चर्चितः। इदानीं पश्यतु, एतदस्ति जातिवा, एतत् सूत्रार्थः चर्चितः। आकृतिग्रहणा जातिः इति, अनुगतसंस्थानव्यङ्ग्या इति तत्र चर्चितमस्ति। अग्रे लिङ्गानां च न सर्वभाक् सकृत् आख्यात निर्ग्राह्य इति द्वितीयं लक्षणं। लिङ्गानां च न सर्वभाक् सकृत् आख्यात निर्ग्राह्य इति अस्ति। इति तत्र द्वितीयं लक्षणम् अस्ति। तत्र अग्रे तत्र एवमस्ति। इदानीम् अनुगत संस्थान विशेषा जातिः इति तत्र उक्तम्। यदि केवलं वयम् उक्तं लक्षणं यदि वयं स्वीकुर्मः तर्हि यदा वृषलत्वम् इति अस्ति। वृषलत्वम् इति अस्ति। यदि वयम् अवयवसन्निवेशं स्वीकुर्मः जातिलक्षणं, केवलं तदेव स्वीकुर्मः तर्हि वृषलः इति कश्चन वृषलः, शूद्रः, सेवकः, वृषलः। वृषलत्वम् इति तस्य जाति भवति। वृषलत्वम् इति तस्य जाति भवितुं नार्हति। किमर्थं? तादृश अनुगतसंस्थानव्यङ्ग्यत्वम् अन्यत्रापि अस्ति। यदा वृषलस्य अवयवसन्निवेशः अनुगतसंस्थानत्वं कुत्रापि भवति, ब्राह्मणे अपि भवति। ब्राह्मणस्यापि पादद्वयं भवति, हस्तद्वयं भवति, शरीराकारः भवति, मानवाकारः भवति। यथा वृषलस्य अस्ति तद् ब्राह्मणस्यापि भवति, क्षत्रियस्यापि भवति, वैश्यस्यापि भवति। तर्हि किं भवति? अनुगतसंस्थानव्यङ्ग्यत्वं जातिः इति वयं केवलं स्वीकुर्मः तर्हि समस्या का भवति? एतदेव लक्षणं भवति चेत् वृषलत्व आदि जाति इति वक्तुं वयं न शक्नुमः। केवलं वृषलत्वम् इति नास्ति, तादृश अन्यविषयेषु अपि न शक्यते। किमर्थं? वृषलस्य या आकृतिः, सा आकृतिः अथवा अवयवसन्निवेशः ब्राह्मणादिषु अपि दृश्यते। तस्मात् किं भवति? वृषलत्वम् अनुगतसंस्थानव्यङ्ग्यम् इति कल्पयितुं न शक्यते, इति न शक्यते। तस्मात् तत्र किं भवति? ङीष्प्रत्ययः न भवति। यदा वृषली इति प्रयोगः अस्ति, वृषली इति प्रयोगः अस्ति, तद् न भवितुमर्हति। कारणं तस्य जातित्वं न भवति। एतदेव एकं लक्षणं वयं स्वीकुर्मः चेत्, आकृतिग्रहणा जातिः इति एकमेव लक्षणं वयं स्वीकुर्मः तर्हि वृषल इत्यादि शब्देभ्यः किं न भवति? ङीष् प्रत्ययः न भवति। तस्मात् तत्र अपरलक्षणं करणीयम् आपतितं। तदेव द्वितीयं लक्षणं लिङ्गानां च न सर्वभाक् सकृताख्यात निर्ग्राह्य इति। लिङ्गानां च न सर्वभाक् सकृताख्यात निर्ग्राह्य इति। सर्वाणि लिङ्गानि न भजते इति सर्वभाक्। सर्वाणि लिङ्गानि न भजते
इति अर्थे तत्र सर्वभाक् इति शब्दः समासः। तत्र लिङ्गानाम् इति प्रयोगः अस्ति। लिङ्गानाम् इति प्रयोगः वस्तुतः षष्ठी अस्ति चेदपि कर्तृकर्मणोः कृति इति तत्र कर्मार्थे षष्ठी अस्ति। तत्र लिङ्गानाम् इत्यस्य कर्मार्थे षष्ठी अस्ति। लिङ्गानाम् इति कर्तृकर्मणोः कृति इति। तर्हि तत्र कर्म इत्युक्ते तत्र किं भवति? लिङ्गानां च लिङ्गानाम् इति तत्र एवं भवति, लिङ्गानि इति अर्थः भवति। इत्युक्ते कर्मार्थे तत्र प्रयोगः अस्ति। इति लिङ्गानां च न सर्वभाक् इति तस्य शब्दानां परिचयः एवमस्ति। एतस्य विवरणं किञ्चित् दीर्घमस्ति इति कृत्वा वयम् एतस्य विवरणम् इदानीम् अग्रिमे वर्गे वयं कुर्मः। इदानीम् अस्माकं समयः अभवत्। एतस्य विवरणेन सह वयम् अग्रिमवर्गे वयम् आरम्भं कुर्मः। शान्तिमन्त्रेण अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति।